श्री विरचित श्री दक्षिणामूर्ति आदिशङ्कराचार्यविरचित श्रीदक्षिणामूर्तिस्तोत्रं मौनव्याख्या प्रकटितपरब्रह्मतत्त्वं युवानं वर्षिष्ठान्ते वसदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दमूर्तिम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे समीपे भूमिभागे निषन्नं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमेषं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि चित्रं वटतरोर्मूले वृद्धा शिष्या गुरोर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु चिह्नसंशयाः निधये सर्वविद्यानां विषजे भवरोगिणां गुरुवे सर्वलोकानां दक्षिणामूर्तये नमः ॐ नमः प्रणवार्धाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः चिद्घनाय महेशाय वटमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिर्वोद्भूतं यदा निद्रया यस्साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राग्निर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्रचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगीव वयस्त्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमशत्कल्पार्धकं भाषते साक्षात्तत्त्वमशीतिवेदवचसा यो बोधयत्याश्रितान् यस्साक्षात्कर्णाद्भवेन्नः पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये न इदं श्रीदक्षिणामूर्तये नानाछिद्रघटोधरस्थितमहादीपप्रभाश्वरं ज्ञानं यस्य तु चक्षुरादिकर्णाद्वारा बहिस्पन्दते। जानामीति तमेव समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः स्त्रीबालान्दजडोपमास्त्वहमिति भ्रान्तां भृशं वादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादनात् सन्मात्रः कर्णोपसंहरणतो यो भूत्सु पुमान् जाग्रत्स्वाप्नमिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये बाल्यादिष्वपि जागृदादिषु तथा सर्वा स्वस्त्वास्वपि व्यावृत्तास्वनुवर्तमानमहमित्यन्तं स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामिसम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जाग्रति जाग्रतिवाय एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये भूरम्भांसनलो निलोम्बर्महर्नादोहि मां सुपुमान् नित्याभातिचराचरात्मकमिदं यस्त्यैव मूर्त्यष्टकम् नान्यत्किञ्चन विद्यते यस्मात् यस्मात्परस्माद्विभोः तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुस्मिंस्तवे तेनाश्च श्रवणात्तदर्धमनना ध्यानाश्च सङ्कीर्तनात् సర్వాత్మత్వమహావిభూతి సహితం స్యాదీశ్వరత్వం స్వత చైశ్వర్యమవ్యాహతం ఓం శ్రీ దక్షిణామూర్త ఈ స్తోత్రం కనుక మీకు నచ్చినట్లయితే ఈ ఛానల్ని వెంటనే సబ్స్క్రైబ్ చేసుకోండి కామెంట్ చేయండి లైక్ చేయండి షేర్ చేయండి Thank you so much.